श्रीरामो भरतः कृष्णो भीष्मो धर्मस्तथार्जुनः मार्कण्डेयो हरिश्चन्द्रः प्रह्लादो नारदो ध्रुवः हनुमान् जनको व्यासो वसिष्ठश्चशुगो बलिः दधीचि विश्वकर्माणो प्रतो वाल्मीकिभार्गवाः भगीरथश्चैकलव्यो मनोर्धन्वन्तरिस्तथा शिविश्चरन्ति देवश्च पुराणो कीर्तयः बुद्धाजिनेन्द्रा गोरक्षः पाणिनिष्ठपतञ्जलिः शङ्करो मध्वनिम्बार्कौ श्रीरामानुजवल्लभौ जूलेलालोकचैतन्यः तिरुवल्लुवरस्तथा नायन्मालालवाराश्च कंबश्च बसवेश्वरः देवलुरविदासश्च कबीरो गुरुनानकः नरसिंहतुलसीदासो दशमेशो दृढव्रतः श्रीमच्छङ्करदेवश्च बन्धुसायनमाधवौ ज्ञानेश्वरस्तुकारामो रामदासः पुरन्दरः बिरसा सहजानन्दो रामानन्दस्तथा महान् वितरन्तु सदैवैते दैवेन सद्गुणसम्पदम् भरतः श्रीकालिदासः श्रीभोजो जकणस्तथा सूरदासस्त्यागराजो रसकानश्च सद्कविः रविवर्मा भातकण्डे भाग्यचन्द्रस्य भूपतिः कलावन्तश्च विख्याताः स्मरणीया निरन्तरम् अगस्त्यं कम्बुकं विन्यो राजेन्द्रशोलवंशजः अशोकपुष्यमित्रश्च खारवेरसुनीतिमान् चाणक्यचन्द्रगुप्तौ च विक्रमशालिवाहनः समुद्रगुप्तः श्रीहर्षः शैलेन्द्रो वप्पराबलः